तृतीयस्कन्धः अथ पञ्चदशोऽध्यायः 15th chapter from sloka 32 मुनय ऊचुः को वामिहैत्य भगवत्परिचर्ययोचैः तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वाम् को वा आत्मवत्कुहकयोः परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षौ आत्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयो सुरलिङ्गिनो किम् युत्पादितं युदरभेदि भयं यतोऽस्य तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् लोकानितो व्रजमनन्तरभावदृष्ट्या पापीयशस्त्रयैमे रिपवोऽस्य यत्र तेषामितीरितमुग्भुभाववधार्य घोरम् तं ब्रह्मदण्डमनिवारण अस्त्रपूगैः सद्यो हरेरनुचरावुरुबिभ्यतस्तत्
पादग्रहौ अपतताम् अतिकातरेण भूयादघोनि भगवद्भिरकारिदण्डो यो नो हरेत सुरहेलनमप्यशेषम् मा वो नुतापकलया भगवत्स्मृतिघ्नः मोहो भवेदिह तु नो व्रजतोरधोधः एवं तदैव भगवान् अरविन्दनाभः स्वानाविबुध्य सदतिक्रमम् आर्यहृद्यः तस्मिन् ययौ परमहंस महामुनीन अन्वेषणीय चरणौ चलयन् सहस्री तं त्वागतं प्रतिहृतौपैकं स्वपुंभिः ते चक्षताक्ष विषयं स्वसमाधिभाग्यम् हंसश्रियोर्व्यजनयो शिववायुलोलच्छुभ्रातपत्र शशिकेसर शीकराम्बु कृत्स्नः प्रसाद सुमुखं स्पृहणीय धाम स्नेहावलोककलया हृदि संस्पृशन्तम् श्यामे पृतावुरसि शोभितया श्रिया स्वः
चूडामणिं सुभगयन्तमिवात्मधिष्ण्यम् पीतांशुके पृतुनितं विनिविस्फुरन्त्या काञ्च्यालिभिर्विरुतया वनमालया च वल्गु प्रकोष्ठवलयं विनता सुतांसे विन्यस्तहस्तमितरेण धुनानमब्जम् विद्युक्षिपन्मकरकुण्डलमण्डनार्धगण्डस्थलोन्नसमुखं मणिमत्किरीटम् दोर्दण्डषण्डविवरे हरता परार्ध्यहारेण कन्दर्गतेन च कौस्तुभेन अत्रोपशिष्टमिति चोत्स्मित इन्दिरायाः स्वानां धिया विरचितं बहुसौष्ठवाढ्यम् मह्यं भवस्य भवतां च भजन्तमङ्गम् नेमुर्निरीक्ष्य न वितृप्तद्विषो मुदाकैः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिस्स तुलसी मकरन्दवायुः अन्तर्गतस्वविवरेण चकार तेषाम् संक्षोभमक्षरजुषामपि चित्ततन्वोः
देवा अमुष्य वदनासित पद्मकोशम् उद्वीक्ष सुन्दरतराधर कुन्दहासम् लब्धाशिषः पुनरवेक्ष्य तदीयमङ्घ्रिद्वन्द्वं न कारुणमणिश्रयनं निदद्युः पुंसां गतिं मृगयतामिह योगमार्गैः ध्यानास्पदं बहुमतं नयनाभिरामम् औंस्तम्बपुर्दर्शयानमनन्यसिद्धेः औत्पत्तिकै समगृणन्युतम् अष्टभोगैः कुमाराऊचुः योऽन्तर्हितो हृदि गतोऽपि दुरात्मनां त्वम् तोऽद्यैव नो नयनमूलमनन्तराधः यर्ह्येव कर्णविवरेण गुहां गतो नः पित्रानुवर्णितरः भवदुद्भवेन तं त्वां विदाम भगवन् परमात्मतत्त्वम् तत्त्वेन सम्प्रतिरतिं रचयन्तमेष यत्तेनुतापविदितै दृढभक्तियोगैः उद्ग्रन्थयो हृदि विदुर्मुनयो विरागा
नात्यन्तिकं विगणयन्त्यपि ते प्रसादम् किन्तु अन्यदर्पितभयं भ्रुव उन्नयैस्ते एङ्गत्वदङ्घ्रिशरणा भवतः कथायाः कीर्तन्यतीर्थयशसः कुशलारसख्याः कामं भवस्व वृजनैर्निरगेषु नस्ताच्चेतो लिवद्यति नुते पदयोरमेत वाचस्तनस्तुलनिव शिव यदि तेङ्घ्रिशोभागा वाचस्तनस्तुल शिव यदि तेङ्घ्रिशोभागा पूर्येत ते गुणगणैर्यदि कर्णरन्ध्रः राधुश्च कर्त यदिदं पुरुहूत रूपम् तेनेश निर्वृतिमवापुरलं दृशो नः तस्माइदं भगवते नम इद्विधेम यो नात्मनां दुरुदयो भगवान् प्रतीतः